कृत्वा अस्मिन् रक्षासूत्रे ओंकारकोटकाय विद्महे महानागाय धीमहि तन्नो वासुकी प्रचोदयात्। रक्षासूत्रे वासुकीमावाहयामि वासुकी नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि तत्सन्मासं समर्पयामि आयोः आयुर्भागं समर्पयामि अस्तयोः आयुर्भागं समर्पयामि उभयासमनीं समर्पयामि समयामि स्नानानुभासमनीं समर्पयामि वस्त्रार्थे अक्षतार्थम् आभरणार्थम् अलङ्करणार्थम् अक्षतान् समर्पयामि दिव्यपरिमळ गन्धान् समर्पयामि दिव्यपरिमळगन्धान् समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमसिन्दूराभरणां समर्पयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि वनस्पत्युद्भवो दिव्यो गन्धाढ्यो गन्धर्वताम् आगेयसर्वदेवानां धूपोऽयं प्रदक्ष्यताम् धूपमाग्रापयामि यथा भागशः ॐ भूर्भुवः स्वः तत्सर्वरेण्यं भर्गो देवस्य धीमहि यो यो न प्रचोदयात्।